अथ सप्तमाध्याये प्रथमः पादः। युवोरनाकौ आयनेयीनीयः फढ ख छ घां प्रत्ययादीनां झोन्तः अदभ्यस्तात् आत्मनेपदेष्वनतः शीङ्गोरुट् वेत्तेर्विभाषा बहुलं छन्दसि अतोऽभिस ऐस् बहुलं छन्दसि नेदमदसोरकोः टाङ्गसि ङसामि नात्स्याः ङेर्यः सर्वनाम्नः स्मै ङसि ङ्योः स्मात् स्मिनौ पूर्वादिभ्यो नवभ्यो वा जसः शी औङ्ग आपः नपुंसकाच्च जश्चसोः शिः अष्टाभ्य औष् षड्भ्यो लुक् स्वमोर्नपुंसकात् अतोम् अद् डतरादिभ्यः पञ्चभ्यः नेतराच्छन्दसि युष्मदस्मद्भ्यां ङसोष ङे प्रथमयोरं शसो न भ्यसोभ्यं पञ्चम्या अत् एकवचनस्य च साम आकम् आत औणलः तुह्योस्तातङ्गाशिष्यन्यतरस्यां विदेहे शतुर्वसुः समासेनै पूर्वे क्त्वोऽल्यप् क्त्वापि छन्दसि सुपां सुलुक् पूर्वसवर्णाच्छेयाडाड्याया जालः अमोमश् लोपस्त आत्मनेपदेषु ध्वमो ध्वात् यजध्वैनमिति च तस्य तात तप्तनप्तनथनाश्च इदन्तोमसि क्त्वोयक् इष्ट्वीनमिति च स्नात्व्यादयश्च आज्यसेरसुक् अश्वक्षीरवृषलवणानामात्मप्रीतौ क्यचि आमि सर्वनाम्नः सुट् त्रेस्त्रयः ह्रस्वनद्यापोनुट् षट् चतुर्भ्यश्च श्रीग्रामण्योश्छन्दसि गोःपादान्ते इदितो नुं धातोः शेमुचादीनां मस्जिनशोर्झलि रधिजभोरचि नेट्यलिटि रधेः रभेरशब्लिटोः लभेश्च आङ्गोयि उपात् प्रशंसायाम् उपसर्गात् खल्घयोः न सुदुर्भ्यां केवलाभ्यां विभाषा चिण्णमुलोः उगिदचां सर्वनामस्थाने धातोः युजेरसमासे नपुंसकस्य झलचः इकोचि विभक्तौ तृतीयादिषु भाषितपुंस्कं पुंवद्गालवस्य अस्थिदधिसक्थ्यक्ष्णामनङ् उदात्तः छन्दस्यपि दृश्यते ई च द्विवचने नाभ्यस्ताच्छतुः वानपुंसकस्य आच्छीनद्योर्नुं शप्ष्यनोर्नित्यं सावनडुहः दृक्स्ववस्वतवसां छन्दसि दिव औत् पथिमथ्यरिभुक्षामात् इतोत् सर्वनामस्थाने थोन्थः भस्यटेर्लोपः पुंसोऽसुङ् गोतोणित् णलुत्तमो वा सख्युरसम्बुद्धौ अनङ्सौ ऋदुशनस्पुरुदंसोनेहसां च त्रिज्वत् क्रोष्टुः स्त्रियां च विभाषा तृतीयादिष्वचि चतुरनडुहोरामुदात्तः संबुद्धौ रीत इद्धातोः उपधायाश्च उदोष्ठ्यपूर्वस्य बहुलं छन्दसि। इति सप्तमाध्याये प्रथमः पादः। अथ सप्तमाध्याये द्वितीयः पादः। सिचिवृद्धिः परस्मैपदेषु अतो हृल्रान्तस्य वदव्रज हलन्तस्याचः नेटि ह्म्यन्तक्षणश्वसजागरिणीष्वेदिताम् ऊर्णोतेर्विभाषा अतो हदादेर्लघोः नेड् वशीकृति तितुत्रतथसिसुसरकसेषु च एका च उपदेशेनुदात्तात् श्रीवकः किति सनिग्रहगुहोश्च क्रिश्रीभ्रीव्रीस्तुदृसृश्रुवो लिटि श्वीदितो निष्ठायां यस्य विभाषा आदितश्च विभाषाभावादिकर्मणोः क्षुब्धस्वान्तध्वान्तलग्नम्लिष्टविरिब्धफाण्टबाढानि मन्थमनस्तमः सक्ताविस्पष्टस्वरानायासभृशेषु धृषिषसि वैयात्ये दृढः स्थूलबलयोः प्रभौ परिवृढः कृच्छ्रगहनयोः कषः
घुषिरविशब्दने अर्देः संनिविभ्यः अभेश्चाविदूर्ये णेरध्ययने वृत्तं वादान्तशान्तपूर्णदस्तस्पष्टच्छन्नज्ञप्ताः ऋष्यमत्वरसङ्घुषास्वनां हृषेर्लोमसु अपचितश्च हृहोरेश्छन्दसि अपरिह्वृताश्च सोमे ह्वरितः ग्रसितस्कभितस्तभितोत्तभितच्चत्तविकस्ताविशस्त्रीशंस्त्रीशास्त्री तरुत्री तरूत्री वरुत्री वरूत्री वरूत्रीरुज्ज्वलिति क्षरिति क्षमिति वमित्यमितीति च आर्धधातुकस्येण वलादेः स्नुक्रमोरनात्मने पदनिमित्ते ग्रहो लिटि दीर्घः व्रीतो वा न लिङ्गि सिचि च परस्मैपदेषु इट् सनि वा लिङ् सिचोरात्मनेपदेषु ऋतश्च संयोगादेः स्वरति सूति सूयति धूयूदितो वा रथादिभ्यश्च निरः कुशः इणनिष्ठायां तीषसः लुभरुषरिषः सनीवन्तर्धभ्रजदम्भुश्रीस्व्रीयूर्णो भरज्यपि सनां क्लिशः क्त्वानिष्ठयोः पूङ्गश्च वसति क्षुधोरिट् ऐञ्चेः पूजायां लुभो विमोहने ज्रीवृष्ट्योः क्त्वि उदितो वा सेसिचि कृतच्रितच्छ्रिदत्रिदनृतः गमेरिट् परस्मैपदेषु न वृद्भ्यश्चतुर्भ्यः तासि च क्लृपः अचस्तास्वत्थल्यनिटो नित्यम् उपदेशे त्वतः ऋतो भारद्वाजस्य बभूथाततन्थजगृभ्म ववर्थेति निगमे विभाषा सृजिदृशोः इडर्त्यर्तिव्ययतीनां वस्वेकाजाद्घसां विभाषा गमहनविदविषां सनिंससनिवांसं ऋद्धनोः स्ये ऐञ्जेः सिचि स्तुसुधूभ्यः परस्मैपदेषु यमरमनमातां सक्च स्मी पूङ्रञ्ज्वषां सनि किरश्च पञ्चभ्यः रुदादिभ्यः सार्वधातुके ईशहसे ईडजनोर्ध्वे च लिङ्गः सलोपोऽनन्त्यस्य अतो ये यः आतोङितः आनेमुक ईदासः अष्टन आविभक्तौ रायो हलि युष्मदस्मदोरनादेशे द्वितीयायां च प्रथमायाश्च द्विवचने भाषायां योचि शेषे लोपः मपर्यन्तस्य युवावौ द्विवचने यूयवयौ जसि त्वाहौसौ तुभ्यमह्यौ ङयि तव ममौ ङसि त्वमावेकवचने प्रत्ययोत्तरपदयोश्च त्रिचतुरोः स्त्रियां तिस्रि चतस्रि अचिररितः जराया जरसन्यतरस्यां त्यदादीनामः किमः कः कुतिहोः क्वाति तदोः सह सावनन्त्ययोः अदस औ सुलोपश्च इदमोमः दश्च यः सौ इदोय पुंसि अनाप्यकः हलिलोपः मृजेर्वृद्धिः अचोयणिति अत उपधायाः तद्धितेष्वचामादेः किति च इति सप्तमाध्याये द्वितीयः पादः। अथ सप्तमाध्याये तृतीयः पादः। देविका शिंशपादित्यवाड् दीर्घसत्रश्रेयसामात् केकयमित्रयुप्रलयानां यादेर्यः न यवाभ्यां पदान्ताभ्यां पूर्वौ तु ताभ्यामैज् द्वारादीनां च न्यग्रोधस्य च केवलस्य न कर्मव्यतिहारे स्वागतादीनां च श्वादेर्यि पदान्तस्यान्यतरस्याम् उत्तरपदस्य अवयवाद् सुसर्वार्धाज्जनपदस्य दिशो मद्राणां प्राचां ग्रामनगराणां संख्यायाः संवत्सरसंख्यस्य च वर्षस्या भविष्यति परिमाणान्तस्या संज्ञाशाणयोः जे प्रोष्ठपदानां हृद्भगसिन्ध्वन्ते पूर्वपदस्य च अनुशतिकादीनां च देवताद्वन्द्वे च नेन्द्रस्य परस्य दीर्घाच्च वरुणस्य
प्राचां नगरान्ते जङ्गलधेनुवलजान्तस्य विभाषितमुत्तरम् अर्धात् परिमाणस्य पूर्वस्य तु वा नातः परस्य प्रवाहणस्य ढे तत्प्रत्ययस्य च नयः शुचीश्वरक्षेत्रज्ञकुशलनिपुणानां यथा तथा यथा पुरयोः पर्यायेण हनस्तो चिण्णलोः आतोयुक चिणकृतोः नोदात्तोपदेशस्य मान्तस्यानाचमेः जनिवध्योश्च अर्तिह्रीव्लीरीक्नूयी क्ष्म्यायातां पुगणौ शाच्छासाह्वाव्यावेपां वो विधूनने जुक लीलोर्नुग्लुकावन्यतरस्यां स्नेहविपातने भियो हेतुभयेषुक स्फायो वः शदेरगतौतः रुहः पोन्यतरस्यां प्रत्ययस्थात् कात् पूर्वस्यात् इदाप्यसुपः न यासयोः उदीचामातः स्थाने यकपूर्वायाः भस्त्रैषाजाज्याद्वास्वा नैपूर्वाणामपि अभाषितपुंस्काच्च आदाचार्याणां ठस्येकः इषुसुक्तान्तात् कः चजोः कु घिण्यतोः न्यङ्क्वादीनां च होहन्तेर्णिन्नेषु अभ्यासाच्च हेरचङि संलिटोर्जेः विभाषाचेः न क्वादेः अजिव्रज्योश्च भुजन्युब्जौ पाण्युपतापयोः प्रयाजानुयाजौ यज्ञाङ्गे वञ्चेर्गतौ ओक उचः के ण्य आवश्यके यजया च रुच प्रवचर्चश्च वचो शब्दसंज्ञायां प्रयोज्य नियोज्यौ शक्यार्थे भोज्यं भक्ष्ये घोरलोपो लेटि वा ओतः श्यनि क्षस्याचि लुग्वा दुहदिह लिह गुहामात्मने पदे दन्त्ये शमामष्टानां दीर्घः श्यनि ष्ठिवुक्लमुचमां शिति क्रमः परस्मैपदेषु इषुगमियमां छः पाघ्राधमास्थाम्नादाणदृश्यर्ति सर्ति शदसदां पिबजिघ्रधमतिष्ठमनयच्छ पश्यर्च्छधौषीयसीदाः ज्याजनोर्जा प्वादीनां ह्रस्वः मीनातेर्निगमे मिदेर्गुणः जुसि च सार्वधातुकार्धधातुकयोः जाग्रो विचिण्णल् पुगन्तलघुपधस्य च नाभ्यस्तस्याचि पिति सार्वधातुके भूसुवोस्तिङि उतो वृद्धिर्लुकिहलि ऊर्णोतेर्विभाषा गुणोपृक्ते तृणः इं भ्रुव ईट् यङो वा तुरुस्तु शम्यमः सार्वधातुके अस्ति सिचो पृक्ते बहुलं छन्दसि रुदश्च पञ्चभ्यः अडगार्ग्यगालवयोः अधः सर्वेषाम् अतो दीर्घो यञि सुपि च बहुवचने झल्येत ओसि च आङ्गी चापः सम्बुद्धौ च अम्बार्थनद्योर्ह्रस्वः ह्रस्वस्य गुणः जसि च ऋतोऽङ्गी सर्वनामस्थानयोः घेर्ङिति आणनद्याः याडापः सर्वनाम्नः स्याड्ह्रस्वश्च विभाषा द्वितीया तृतीयाभ्यां ङेरां नद्यां नीभ्यः इदुद्भ्याम् औदच्च घेः आङ्गो नास्त्रियाम् इति सप्तमाध्याये तृतीयः पादः। अथ सप्तमाध्याये चतुर्थः पादः। णौ चङ्ग्युपधाया ह्रस्वः नाग्लोपि शास्वृदितां भ्राजभासभाषदीपजीवमीलपीडामन्यतरस्यां लोपः पिबतेरिचाभ्यासस्य तिष्ठतेरित् जिघ्रतेर्वा उर्रित् नित्यं छन्दसि दयतेर्दिगिलिटि ऋतश्च संयोगादेर्गुणः ऋच्छत्रीतां श्रीद्रीप्रां ह्रस्वो वा केणः न कपि आपोन्यतरस्यां ऋदृशोऽङ्गी गुणः अस्य ते स्थुक् श्वयतेरः पतः पुं वच उम् शीङ्गः सार्वधातुके गुणः अयङ्गी क्ङिति उपसर्गाध्रस्व ऊहतेः एतेर्लिङि अकृत सार्वधातुकयोर्दीर्घः च्वौ च
रीङ् ऋतः ऋङ् शयग्लिङ्क्षु गुणोर्तिसंयोगाद्योः यङि च ईघ्राधमोः अस्य च्वौ केचि च अशनायोदन्यधनाया बुभुक्षा पिपासा गर्धेषु न छन्दस्य पुत्रस्य दुरस्युर्द्रविणस्युर्वृषण्यति रिषण्यति अश्वाघस्यात् देवसुम्नयोर्यजुषि काठके कव्यध्वरपृतनस्यर्चिलोपः द्यतिस्यतिमास्थामित्तिकिति शाच्छोरन्यतरस्यां दधातेर्हिः जहातेश्च क्त्वि विभाषा छन्दसि सुधितवसुधितनेमधितधिष्वधिषीय च दोदद्घोः अच उपसर्गात्तः अपोऽभि सह स्यार्धधातुके तासस्त्योर्लोपः रि च ह एति ये वर्णयोर्दीधिवेव्योः सनि मी मा घूरभलभशकपतपदाम च इस् आपज्यप्यरिधामीत् दम्भ इच्च मुचो कर्मकस्य गुणो वा अत्र लोपोऽभ्यासस्य ह्रस्वः हलादिः शेषः शरपूर्वाः खयः कुहोश्चुः न कवतेर्यङि कृशेश्छन्दसि दाधर्ति दर्धर्ति दर्धर्षि वो भूतु ते तिक्ते लर्ष्यापनिफणत संसनिष्यदत् करिक्रत कनिक्रदद् भरिभ्रद दविद्वतोद विद्युतत्तरित्रतः सरीसृपतं वरी वृजन् मर्मृज्यागनिगन्तीति च उरत द्युतिस्वाप्योः सम्प्रसारणं व्यथोलिटि दीर्घ इणः किति अत आदेः तस्मान्नुड् द्विहलः अश्नोतेश्च भवतेरः ससुवेति निगमे निजां त्रयाणां गुणः श्लौ भ्रेयामित अर्तिपिपर्त्योश्च बहुलं छन्दसि सन्यतः ओह पूयणज्यपरे स्रवति शृणोति द्रवति प्रवति प्लवति च्यवति नाम वा गुणो यङ्ग्लुकोः दीर्घो कितः नीग् वञ्चु स्रंसु ध्वंसु भ्रंसु कसपतपदस्कन्दां नुगतोऽनुनासिकान्तस्य जप जभ दह दश भञ्जपशां च चरफलोश्च उत्परस्यातः ति च ऋग्ऋदुपधस्य च ऋग्ऋकौ च लुकि ऋतश्च सन्वल्लघुनि चङ् परे न ग्लोपे दीर्घो लघोः अत स्मृद्री त्वर प्रथमृदस्त्रीस्पशां विभाषा वेष्टिचेष्ट्योः ई च गणः इति सप्तमाध्याये चतुर्थः पादः।